प्रियमित्राणि नमस्कारः। संस्कृतभारत्याः पत्राचारद्वारा संस्कृतम् इत्यस्मिन् पाठ्यक्रमे भवतां स्वागतम्। अद्य वयं कोविदः इति पाठ्यपुस्तकस्य प्रथमाध्यायस्य सप्तमं भागं पठिष्यामः। भागस्य नाम वर्तते संस्कृतग्रन्थकारपरिचयः। मित्राणि, अस्य भागस्य उद्देश्यं वर्तते यत् संस्कृतसाहित्ये विद्यमानानां महतां संस्कृतकवीनां परिचयज्ञानम् इति। तर्हि कृपया स्वपाठ्यपुस्तकस्य 22तमं पृष्ठम् उद्घाटयन्तु। तत्र एकः उत्तमः श्लोकः प्रदत्तः वर्तते। तं श्लोकं वयं पठामः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। श्लोकेन अनेन ज्ञायते यत् इदानीं वाल्मीकेः चर्चां वयं कुर्मः। रामायणम् आदिकाव्यम् इति प्रसिद्धम्। इतिहासग्रन्थः इत्यपि भाव्यते एतत्। मित्राणि, रामायणम् आदिकाव्यम् इत्युच्यते, अर्थात् संस्कृतसाहित्यस्य प्रथमं काव्यमिदम्। अतः वाल्मीकिः अपि आदिकविः इति वक्तुं शक्यते। रामायणम् इतिहासग्रन्थः अपि उच्यते। मित्राणि, सनातनधर्मग्रन्थः इत्यपि मन्यते। एतस्य ग्रन्थस्य रचयिता वाल्मीकिः इति स्पष्टमेव। इदानीं वाल्मीकिः इत्यस्य नाम वाल्मीकिः कथं जातम् इत्यस्मिन् विषये एका कथा वर्तते। तां कथां वयं पठामः। किरातकुले उत्पन्नः सः अर्थात् वाल्मीकिः नारदस्य उपदेशात् तपः अकरोत्। तस्य शरीरम् आवृत्य वल्मीकः उत्पन्नः। ततः सः बहिः आगतः इत्यतः तस्य नाम वाल्मीकिः इति जातम् इति काचित् कथा श्रूयते। नारद जी द्वारा प्रेरित होकर वाल्मीकि तपस्या करने चले जाते हैं और घोर तपस्या के कारण उनके शरीर पर बाम्बी उत्पन्न हो जाता है। उस बाम्बी से उत्पन्न होने के कारण उनका नाम वाल्मीकि ही पड़ता है। रामायण ग्रन्थस्य रचनाविषयेपि एका कथा प्रसिद्धा वर्तते। तां कथां वयं पठामः। तमसा नदीं स्नानार्थं गच्छन् वाल्मीकिः व्याधेन मारितं क्रौञ्चं पश्यति। तदा शोकाकुलः सः मा निषाद प्रतिष्ठां त्वमगमः शाश्वतीः समाः इति व्याधं शपति। ततः नारदमुखात् रामस्य कथां श्रुत्वा सः रामायणं रचयति। सीतारामयोः वियोगः रामायणस्य मुख्यं कथावस्तु। अत्र वियोगः इति उच्यते। अतः निषादेन यदा क्रौञ्चपक्षिः हतः तामेव कथाम् आधारीकृत्य नारदमुखात् यदा रामायणस्य कथा श्रुता तदानीं सीतारामयोः वियोगमाधारीकृत्य रामायणस्य रचना अनेन कृता। इदानीं कालविषये यदि वयं पश्यामः तर्हि महाभारते रामायणस्य कथा वर्णिता दृश्यते। पाणिनेः अष्टाध्याय्याम् अपि कैकेयी कौशल्यादयाः शब्दाः दृश्यन्ते। अतः रामायणं महाभारतात् पाणिनेः च पूर्वम् आसीत् इति स्पष्टम्। रामायणं तत्कर्ता वाल्मीकिः च कदा आसीत् इति विषये मतभेदाः बहवः सन्ति। तथापि एतावत् वक्तुं शक्यते यत् वाल्मीकिः रामायणं क्रैस्तपूर्वं
5,000 पूर्वं रचितवान् इति। अर्थात काल के विषय में जब हम चर्चा कर रहे हैं तो महाभारत में भी रामायण की कथा प्राप्त होती है और पाणिनि द्वारा विरचित अष्टाध्यायी जो कि कई वर्षों पूर्व की कृति मानी जाती है उसमें भी कौशल्या और कैकेयी इत्यादि प्रयोग प्राप्त होते हैं। तो उसके आधार पर हम कह सकते हैं कि रामायण महाभारत और अष्टाध्यायी से भी पूर्व का ग्रंथ है। रामायणे 24,000 श्लोकाः सन्ति। रामायणस्य प्रतिसहस्रतमश्लोकस्य आदौ गायत्री मंत्रस्य एकैकम् अक्षरं प्राप्यते। पाठभेदादयः न भवेयुः इति उद्देशेन एवं कृतं स्यात् कविना। रामायणं सर्वासु भारतीयभाषासु बह्वीषु विदेशीयभाषासु च उपलभ्यते। एतस्मात् रामायणस्य जनप्रियता ज्ञाता भवति। रामायण में 24,000 श्लोक विद्यमान हैं और प्रत्येक सहस्र श्लोक पर अर्थात 1000 श्लोक समाप्त होने पर गायत्री मंत्र का एक अक्षर उन्होंने वहाँ पे दिया हुआ है। यद्यपि पाठ भेद ना हो इस उद्देश्य से कवि ने शायद यह कार्य किया हो। सभी भारतीय भाषाओं में रामायण का अनुवाद उपलब्ध है। न केवल भारतीय भाषाओं में अपितु विदेशी भाषाओं में भी रामायण का अनुवाद उपलब्ध होता है। इससे रामायण की लोकप्रियता ज्ञात होती है। इदानीं वाल्मीकेः भाषाशैलीं यदि वयं पश्यामः, रामायणे कीदृशी भाषा आसीत् इति अस्मिन् यदि वयम् अवधानं यच्छामः तर्हि वाल्मीकेः शैली ललिता, सरला, सुंदरी च। श्रीरामस्य धर्मनिष्ठा, सीतायाः सौशील्यं, भरतस्य भ्रातृवात्सल्यं, लक्ष्मणस्य कर्तव्यनिष्ठा, आञ्जनेयस्य कार्यदक्षता, सुग्रीवस्य सौहार्दभावः इत्यादयः अंशाः अतिरमणीयतया चित्रिताः तेन। संस्कृतसाहित्यनिर्माणे वाल्मीकिः शक्पुरुषः इत्यत्र न अतिशयोक्तिः। वाल्मीकि की शैली जो थी, भाषा शैली, वह अत्यंत सरल, ललित और सुंदर थी। श्री राम की धर्मनिष्ठा, सीता का सौशील्य, भरत का भ्रातृत्व स्नेह, लक्ष्मण की कर्तव्यनिष्ठा, हनुमान की कार्यदक्षता, सुग्रीव का सौहार्द, ये सारे अंश रामायण में अत्यंत रोचक प्रकार से प्रस्तुत की गई हैं। संस्कृत साहित्य के निर्माण में वाल्मीकि और उनकी रचनाएं मानक रूप से प्रतिष्ठित हैं, ऐसा कहना अतिशयोक्ति नहीं होगी। मित्राणि, वाल्मीकि सदृशः एव अन्यतमः ग्रंथकारः वर्तते भगवान् व्यासः। महाभारतस्य रचनाकारः भगवान् व्यासः। वेदानां विभागः अनेन कृतः इत्यतः वेदव्यासः इति एतस्य नाम। द्वीपे अस्य जन्म अभवत् इत्यतः कृष्णद्वैपायनः इत्यपि एतस्य नाम। एतस्य पिता पराशरमुनिः, माता च सत्यवती। महाभारतग्रन्थस्य परिचयं यदि वयं पश्यामः तर्हि महाभारतं 100 श्लोकात्मकः ग्रन्थः वर्तते। महाभारतस्य ग्रन्थस्य यदि वयं परिचयं प्राप्नुमः तर्हि महाभारतं 100 श्लोकात्मकः विस्तृतः ग्रन्थः। व्यासः भारतकथां पुत्रं शुकं शिष्यं वैशम्पायनं च बोधितवान्। वैशम्पायनः जनमेजयं तां कथाम् अवदत्। जनमेजयेन उक्ता भारतकथा एव इदानीम् उपलभ्यते। महाभारत ग्रंथ का यदि हम परिचय देखें तो यह लक्षात्मक श्लोकों से व्याप्त ग्रंथ है और व्यास ने अपने पुत्र
शुक और अपने शिष्य वैशंपायन को सर्वप्रथम महाभारत की कथा सुनाई थी। वैशंपायन ने यह कथा जन्मेजय को दी और जन्मेजय के द्वारा कही हुई महाभारत कथा ही अभी उपलब्ध होती है। रामायणे इव अत्रापि ब्रह्मा व्यासं भारतकथा लेखनाय प्रोत्साहयति। व्यासः योग्यस्य लेखकस्य अभावं वदति। ततः गणेशः भारतकथा लेखनकार्यम् अंगीकरोति। व्यासेन उक्तां भारतकथां सः लिखति च। मित्राणि, जिस प्रकार रामायण को लिखने के लिए नारद जी से प्रेरित हुए थे वाल्मीकि, उसी प्रकार ब्रह्मा ने व्यास जी को महाभारत कथा लिखने के लिए प्रेरित किया था। कथा अत्यंत विस्तृत थी, इसलिए योग्य लेखक का अभाव व्यास जी ने बताया। तब भगवान गणेश ने महाभारत कथा को लिखने का कार्य किया। इससे हम यह कह सकते हैं कि गणेशः महाभारतस्य लेखकः, व्यासः महाभारतस्य वक्ता आसीत्। गणेश ने महाभारत कथा को लिखा और व्यास जी ने महाभारत कथा का वाचन किया। इदानीं कालविषये यदि वयं चर्चां कुर्मः तर्हि आर्यभट्टः वदति यत् क्रिस्ताब्दपूर्व 1131 वर्षे कलियुगस्य आरम्भः अभवत् इति। कलियुगस्य आरम्भदिने श्रीकृष्णः परं धाम गतवान्। ततः 37 वर्षेभ्यः पूर्वं महाभारतयुद्धं प्रवृत्तम्। अतः महाभारतकालः व्यासकालः च प्रायः एषः एव इति निर्णेतुं शक्यम्। आर्यभट्ट का यह कहना था कि क्रिस्ताब्द पूर्व 3101 वर्ष में कलयुग का आरंभ हुआ और कलयुग के आरंभ होने के दिन ही श्री कृष्ण परम धाम को गए। उस दिन से 37 वर्ष पूर्व महाभारत युद्ध हुआ। अतः महाभारत कालः व्यासकालः च एष एव इति निर्णेतुं शक्यते। इसलिए व्यास और महाभारत दोनों का काल यही है, ऐसा हम निर्णय कर सकते हैं। महाभारते बह्व्यः उपकथाः उपलभ्यन्ते। अतः भारतकथाम् अवलम्ब्य गद्य पद्य चम्पूकाव्यादीनि बहूनि लिखितानि विविधैः कविभिः। भगवद्गीता, हरिवंशः इत्यादयः अपि महाभारते एव अंतर्भवन्ति। महाभारत में अनेकों उपकथाएं हैं और इन उपकथाओं को लेकर के अनेक गद्य काव्य, पद्य काव्य और चंपू काव्यों का निर्माण हुआ है। भगवद गीता और हरिवंश जैसे ग्रंथ भी इसी के अंतर्गत आते हैं। इदानीं यदि व्यासस्य शैली विषये, भाषा शैली विषये यदि चर्चां कुर्मः तर्हि व्यासस्य शैली अपि वाल्मीकेः एव सरला एव। वाल्मीकि के समान ही व्यास की भाषा शैली भी अत्यंत सरल और सुगम थी। महाभारतम अपि आधिक्येन अष्टुप छंदसा एव उपनिबद्धम अस्ति और महाभारत ग्रंथ में अधिकतया आपको अनुष्टुप छंद मिलेगा, अर्थात इस ग्रंथ में अनुष्टुप छंद का अधिकतया प्रयोग किया गया है। तर्हि मित्राणि, एतस्मिन् भागे अस्माभिः संस्कृतग्रन्थकाराणां विषये किञ्चित् पठितं। सन्ति इतोपि प्रमुखाः ग्रन्थकाराः, येषां विषये अग्रिमपाठेषु वयं पठिष्यामः। धन्यवादः।